यक्षानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्न आशुव। ओम नमो नमः। अहं भवतां समक्षे संस्कृत विषये यत् एकं गीतम् अस्ति तं वदामि, यत् आशाश्र भवन्तः ध्यानेन शृण्वन्तु। अहम् अस्मिन् समये राजीव गान्धी परिसरे यत् संस्कृत कर्नाटके अस्ति तत्र अहं पठामि। आशाश्र यत् भवन्तः ध्यानेन शृण्वन्तु। मनसा सततं स्मरणीयं लोकहितं मम करणीयं, लोकहितं मम करणीयं। न भोगभवने रमणीयं न च सुखशयने शयनीयं, अहर्निशं जागरणीयं लोकहितं मम करणीयं, लोकहितं मम करणीयं। न जातु दुःखं गणनीयं न च निजसौख्यं मननीयं, कार्यक्षेत्रे त्वरणीयं लोकहितं मम करणीयं, लोकहितं मम करणीयं। दुःखसागरे तरणीयं कष्टपर्वते चरणीयं, विपत्तिविपणे भ्रमणीयं लोकहितं मम करणीयं, लोकहितं मम करणीयं। गहनारण्ये घनान्धकारे बन्धुजनाय स्थिताध्वरे, तत्र मया सञ्चरणीयं लोकहितं मम करणीयं। मनसा सततं स्मरणीयं